सुरभिस्तोत्रम्। पुरंदर उवाच, नमो देव्यै महादेव्यै सुरभ्यै च नमो नमः। गवां बीजस्वरूपायै नमस्ते जगदम्बिके। नमो राधा प्रियायै च पदमांशायै नमो नमः। नमः कृष्ण प्रियायै च गवां मात्रे नमो नमः। कल्पवृक्षस्वरूपायै सर्वेषां सततं परम्, श्रीदायै धनदायै च बुद्धिदायै नमो नमः। शुभदायै प्रसन्नायै गोप्रदायै नमो नमः। यशोदायै सौख्यदायै धर्मदायै नमो नमः। स्तोत्रस्मरणमात्रेण तुष्टा हृष्टा जगत्प्रसूः। आविर्बभूव तत्रैव ब्रह्मलोके सनातनी। महेन्द्राय वरं दत्त्वा वांछितं सर्वदुर्लभं, जगाम सा च गोलोकं ययुर्देवादयो गृहम्। बभूव विश्वं सहसा दुग्धपूर्णं च नारद, दुग्धाद्घृतं ततो यज्ञः ततः प्रीतिस्सुरस्य च। इदं स्तोत्रं महापुण्यं, भक्तियुक्तश्च यः पठेत् स गोमान् धनवांश्चैव कीर्तिवान् पुण्यवान् भवेत्। सुस्नातः सर्वतीर्थेषु सर्वयज्ञेषु दीक्षितः, इहलोके सुखं भुक्त्वा यात्यन्ते कृष्ण मन्दिरम्। सुचिरं निवसेत् तत्र कुरुते कृष्णसेवनम्, न पुनर्भवनं तस्य ब्रह्मपुत्रो भवेत्। इति श्री ब्रह्मवैवर्तपुराणे प्रकृतिखण्डे इन्द्रकृतं सुरभिस्तोत्रं सम्पूर्णम्।